नमस्कार मित्रों, स्वागत है आप सभी का हमारे YouTube चैनल में। आज की इस वीडियो में हम श्री सूर्य कवचम का पाठ करेंगे। इस पितृ पक्ष में जो भी मनुष्य नित्य सूर्य कवचम का पाठ करता है उसके सभी मनोकामनाएं पूर्ण होती है तथा पितरों का आशीर्वाद सदैव उनके साथ बना रहता है। तो चलिए बिना देरी किए श्री सूर्य कवचम का पाठ करते हैं। घृणी में शीर्षकम पातु सूर्य पातु ललाटकम आदित्य पातु नेत्रे दे श्रोत्रे पातु दिवाकर नाशिकां च त्री पातु पातु गडस्थले रवि पातु तरोष्ट मुषणां सुरधरोष्ट महर्पति दंतान पातु जगश्चक्षुः जीवां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शंकरः पाशे पातु पतंगश्च पृष्ठं पातु प्रभाकरः कोक्षीं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातो मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादो मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिर संपति जायते धर्म संचारिणो लोके त्री श्री सूर्यवर्मणा आवृत्तं पुरुषं दृष्टुं सक्ता भय विहलः मित्रयन्तो दवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरण तत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्र गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धि प्रियतदायिनी सुखस्वपेयदासुरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्त समक्षं हृदये मुदा सघनिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिनमणिर् मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रीभिर्व सन्मंत्र पदत्तिं विज्ञायाष्टाक्षरी मेतां ओंकारादि जपेत् कृतिः मंत्रात्मकमिदं वर्म मंत्रवदोपयेस्तथा अमन्दविदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः घृणी मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रीः पातु पातु गडस्थले रविः पातु तरोष्ट मुषणां सुरधरोष्ट महर्पतिः दन्तान् पातु जगश्चक्षुः जीवां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शंकरः पाशे पातु पतंगश्च पृष्ठं पातु प्रभाकरः कोक्षीं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातो मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादो मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिर संपति जायते धर्म संचारिणो लोके त्री श्री सूर्यवर्मणा आवृत्तं पुरुषं दृष्टुं सक्ता भय विहलः मित्रयन्तो दवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरण तत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन्
पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्र गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धि प्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्त समक्षं हृदये मुदा सघनिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिनमणिर् मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रीभिर्व सन्मंत्र पदत्तिं विज्ञायाष्टाक्षरीमेतां ओंकारादि जपेत् कृतिः मन्त्रात्मकमिदं वर्म मन्त्रवदोपयेस्तथा अमन्दविदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः घृणी मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रिः पातु पातु गडस्थले रविः पातु तरोष्टमुषणां सुरधरोष्टमहर्पतिः दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पाशे पातु पतङ्गस्य पृष्ठं पातु प्रभाकरः कोक्षीं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातौ मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पति जायते धर्मसञ्चारिणो लोके त्रिश्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं सक्ता भयविह्वलः मित्रयन्तोदवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्र गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धि प्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्त समक्षं हृदये मुदा सघनिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिनमणिर् मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रीभिर्व सन्मंत्र पदत्तिं विज्ञायाष्टाक्षरीमेतां ओंकारादि जपेत् कृतिः मन्त्रात्मकमिदं वर्म मन्त्रवदोपयेस्तथा अमन्दविदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः घृणी मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रिः पातु पातु गडस्थले रविः पातु तरोष्टमुषणां सुरधरोष्टमहर्पतिः दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पाशे पातु पतङ्गस्य
पृष्ठं पातु प्रभाकरः कोक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातौ मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पति जायते धर्मसञ्चारिणो लोके त्रिश्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं सक्ता भयविह्वलः मित्रयन्तोदवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्र गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धि प्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्तसमक्षं हृदये मुदा सघनिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रीभिर्व सन्मंत्र पदत्तिं विज्ञायाष्टाक्षरी मेतां ओंकारादि जपेत् कृतिः मंत्रात्मकमिदं वर्म मंत्रवदोपयेस्तथा अमन्दविदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं सक्यं वर्षकोटिभिः गृहिणी मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रिः पातु गडस्थले रविः पातुत्तरोष्टमुषणां सुरधरोष्टमहर्पतिः दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पाशे पातु पतङ्गस्य पृष्ठं पातु प्रभाकरः कोक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातौ मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पति जायते धर्मसञ्चारिणो लोके त्रिश्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं सक्ता भयविह्वलः मित्रयन्तोदवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्र गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धि प्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्तसमक्षं हृदये मुदा सघनिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रीभिर्व सन्मंत्र पदत्तिं।
विज्ञायाष्टाक्षरी मेतां ओंकारादि जपेत कृति मंत्रात्मकमिदं वर्म मंत्रवदोपयेस्तथा अमंद विदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां यो इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं सक्यं वर्षकोटिभिः गृहिणी मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रिः पातु पातु गडस्थले रविः पातु तरोष्टमुषणां सुरधरोष्टमहर्पतिः दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पाशे पातु पतंगस्य पृष्ठं पातु प्रभाकरः कोक्षीं दिन्मणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातो मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादो मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पति जायते धर्मसञ्चारिणो लोके त्रिश्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं सक्ता भयविह्वलः मित्रयन्तोदवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्रद्गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिप्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्त समक्षं हृदये मुदा सघनिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिन्मणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंज्ञं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रीभिर्व सन्मंत्र पदत्तिं विज्ञायाष्टाक्षरी मेतां ओंकारादि जपेत कृतिः मंत्रात्मकमिदं वर्म मंत्रवदोपयेस्तथा अमंद विदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां यो इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं सक्यं वर्षकोटिभिः गृहिणी मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रिः पातु पातु गडस्थले रविः पातु तरोष्टमुषणां सुरधरोष्टमहर्पतिः दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पाशे पातु पतंगस्य पृष्ठं पातु प्रभाकरः कोक्षीं दिन्मणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातो मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादो मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पति जायते धर्मसञ्चारिणो लोके त्रिश्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं सक्ता भयविह्वलः मित्रयन्तोदवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते
सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्र गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धि प्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्त समक्षं हृदये मुदा सघनिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिनमणिर् मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रीभिर्व सन्मंत्र पदत्तिं विज्ञायाष्टाक्षरीमेतां ओंकारादि जपेत् कृतिः मंत्रात्मकमिदं वर्म मंत्रवदोपयेस्तथा अमन्दविदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः घृणी मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रिः पातु पातु गडस्थले रविः पातु तरोष्टमुषणां सुरधरोष्टमहर्पतिः दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पाशे पातु पतङ्गस्य पृष्ठं पातु प्रभाकरः कोक्षीं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातौ मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पदि जायते धर्मसञ्चारिणो लोके त्रिश्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं सक्ता भयविह्वलः मित्रयन्तोदवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्र गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धि प्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्त समक्षं हृदये मुदा सघनिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिनमणिर् मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रीभिर्व सन्मंत्र पदत्तिं विज्ञायाष्टाक्षरीमेतां ओंकारादि जपेत् कृतिः मंत्रात्मकमिदं वर्म मंत्रवदोपयेस्तथा अमन्दविदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः घृणी मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रिः पातु पातु गडस्थले रविः पातु तरोष्टमुषणां सुरधरोष्टमहर्पतिः दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः
पाशे पातु पतंगस्य पृष्ठं पातु प्रभाकरः कोक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातो मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पति जायते धर्मसञ्चारिणो लोके त्रिश्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं सक्ता भयविह्वलः मित्रयन्तोदवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्र गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिप्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्तसमक्षं हृदये मुदा सघणिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रिभिर्वसन्मन्त्रपदत्तिं विज्ञायाष्टाक्षरीमेतां ओंकारादि जपेत् कृतिः मन्त्रात्मकमिदं वर्म मन्त्रवदोपयेस्तथा अमन्दविदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः गृणीमे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रिः पातु पातु गडस्थले रविः पातुत्तरोष्टमुषणां सुरधरोष्टमहर्पतिः दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पाशे पातु पतंगस्य पृष्ठं पातु प्रभाकरः कोक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातो मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पति जायते धर्मसञ्चारिणो लोके त्रिश्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं सक्ता भयविह्वलः मित्रयन्तोदवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्र गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिप्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्तसमक्षं हृदये मुदा सघणिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत्
दाभ्याम त्रिभिस्त्रिभिर्व सन्मंत्र पदत्तिम विज्ञायाष्टाक्षरी मेताम ओंकारादि जपेत कृति मंत्रात्मकमिदं वर्म मंत्रवदोपयेस्तथा अमंद विदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः गृहिणी मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे दे श्रोत्रे पातु दिवाकरः नाशिकां च त्रिः पातु गडस्थले रविः पातु तरोष्टमुषणां सुरधरोष्टमहर्पतिः दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पाशे पातु पतंगस्य पृष्ठं पातु प्रभाकरः कोक्षीं दिन्मणिः पातु मध्यं पातु प्रजेश्वरः पात्वं सुमालिनाभिं मे कटिं पातौ मराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पदि जायते धर्मसञ्चारिणो लोके त्रिश्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं सक्ता भयविह्वलः मित्रयन्तोदवन्तस्तं तिरस्कर्तुं तदक्षशं विरोधीनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्विह दध्यते सूर्येति सूरराजेति मित्रेति सुमना स्मरन् पुमान प्राप्नुया दुःखं शाश्वतं सुखं श्रुते सर्वोत्रद्गुणाधारं सूर्येणासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिप्रियतदायिनी सुक्ष्वपे यदा सूरः सवश्यवमुपविष्टवान् याज्ञवल्क्यो सत्वान् सप्तसमक्षं हृदये मुदा सघणिश्च सूर्य आदित्य इस्तपंस सविता रविः कर्म साक्षी दिन्मणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् दाभ्यां त्रिभिस्त्रिभिर्व सन्मंत्र पदत्तिं विज्ञायाष्टाक्षरी मेतां ओंकारादि जपेत कृतिः मंत्रात्मकमिदं वर्म मंत्रवदोपयेस्तथा अमंद विदुषः पुंसो दान्तु दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुद्या समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः इति श्री इत्यादित्यपुराणे उत्तरखंडे याज्ञवल्क विरचितं श्री सूर्यकवचं श्री सूर्यार्पणमस्तु ओम श्री सूर्यनारायणाय नमः।